श्रीमत्तिल्ववने सपेशसदनप्रत्यक्कुब्बो गोपुरा दोभागस्थितचारुसत्मवसतिर्भक्तेष्टकल्पद्रुमः नृत्तानन्दमदोत्कटो गणपतिः संरक्षदातोनिशम् दुर्वासप्रमुखाखिलर्षिविनुदः सर्वेश्वरो गोव्ययः। श्रीमत्तिल्ववनाद्भितं पुरवरं क्षुल्लावुकं प्राणिनाम् इत्याहुर्मुनयकिलेति नितरां ज्ञातुं च ततत्स्यताम् आयान्दं निशिमस्करीन्द्रमभियो दुर्वाससं प्रीणयन् नृत्तं दर्शयति स्मनो गणपति कल्पतरुकल्लोलवदात् देवा नृत्यदीक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्धृतं निजपदं वामेतरं दर्शयन् दत्त्वा तत्तदभीष्टवर्गमनिशं स्वर्गादिलोकनिभुः निन्येय शिवकामिनादतनया कुर्याच्छिवं यो नहम् अस्माकं पुरतश्च कास्तु भगवान् श्रीकल्पकाख्योऽग्रणिः गोविन्दादिसुरार्चितो मृदरसप्राप्त्यै गजेन्द्राननः वाजं यच्छतु निश्चलां श्रियमभि स्वात्ममवोदं परं दारान् पुत्रवरांश्च सर्वविभवं कात्यायनीशात्मजा वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तुल्यभू वै पूजितपादपद्मयुगलं पाशश्चित्रं प्राणिनां दन्तादीनपि षड्भुजेषु ददतं वाञ्छाप्रदत्याप्त्रये स्वाभर्ण्याश्रयिकामधेनुमश्यं श्रीमुख्यसर्वातथम् औमापत्यमिमं स्तवं प्रतिदिनं प्रातर्निशं य पठेत् श्रीमत्कल्पककुञ्जराननकृपापाङ्गावलोकान्नरः यं यं कामयते च तं तमखिलं प्राप्नोति निर्विघ्नतः कैवल्यं च तदान्तिमे वयसि तत्सर्वार्थसिद्धिप्रदम्।